प्रथमोद्धाय मधुकैटव बाध ओम नमः चंडिकायै नमो नमः ओम मार्कण्डेय उवाच सावरणीः सुज्यतनयो यो मूनुः कथत्ये अष्टमः निशामाय तदुत्पत्तिं भीमं च रातगातुतो ममो महामायानुभावेन यथामन्तराधीपः सबभूव महाभागः सावरणीस्तनयो रवे स्वारोचीशे मन्वन्तरे पूर्वं चैत्रो वंशो समुद्भावः रथो नाम राजा भूत्समस्ते शीतिमण्डले तस्य पालयातः धम्मक्रोजः उत्थानि गौरसान बभूवुः शत्रो वो भूपः ओलाभिद्धं शीनस्तथा तस्यात्रैरभवद्युद्धो मोपि रोवलचण्डीनः मुन्नैरोऽपि स तैर्युद्धे ओलाभिद्धं शिभिर्जीजतः ततः पूर्वमायातो निजो देशाधीप आभावत् अक्रान्तः स महाभागैस्त्वैस्तदा प्रोबलाभिरिभिः आमार्तैर्बलिर्भिर्दुष्टैर्दुष्टो बलस्य दूरात्माभिः कोशो बलञ्च अपहीतं तत्रापि सपुरे ततः ततो मृगया व्याजेन हीतगाम्यः सभूपतिः एकाकी हयमारुज्य जगाम गहनं बोलं स तत्राश्रोम मद्राक्षीद बीजवर्ज्यस्य मेधासः प्रशान्तो श्यापदाकीर्णं मुनिशिष्यो पशोभीतं तथो कञ्चित् सकालं च मुनिना तेन सत्प्रीतः ईताश्चेतस्य बीजरं तस्मिन् मुनिवराश्रमे ओयो चिन्तयन्याना तत्रो मम त्याक्रीष्टचेतनः मात्पूर्वैः पालितं पूर्वं मया हीनं पूरं हीतत् मद्भृतैस्तैरो सद्वृत्तैर्धर्मातः आल्यते न वा न जाने सप्रधान मे शूरहस्ति सदा मादः ममो वैरीवशं यातः कानो भोगानुपालापश्यते ये ममानुगता नित्यं प्रसादधोन भोजनैः अनुवृत्तिं ध्रुवं ते आज्य पूर्वन्त्यन्य महीभीतम् असाम्यग व्ययशीलैस्तैः पूर्वादिभिः सततं व्ययं सञ्चीतः सोऽयति दुःखेन क्षयं कोश गमिष्यति एतच्चान्य च सततं चिन्तयामाश पार्थिवः तत्रो विप्रास्यमभ्यासे वैश्योमेकं ददर्शासाः सपृष्ठस्तेन कासत्वं भो हेतुश्च गमने अत्र कः शोक इव कस्मात्त्वं मुनिमाना इव
वालक्षसे इत्याकरणा पचास्तस्य भूपतेः प्राणयोदितं क्रोतुव्याच सातद्वैश्याः कृष्योयावनत नीपं वैश्ययुवाच समाधीर्नाम वैश्य आहामूत्पन्य ध्वनिनाङ्कुले पुत्रोदारैर्नीरस्तश्च धनो लोभादसाधुभिः विहीनश्च धनैर्दारहि पुत्रैरादारायो मे धनं वानभ्यागतो दुःखी नीरस्तोश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशला कुशलात्मीकं प्रवृत्तिं स्वजनानाञ्च दाराणाञ्चात्र संस्थितः इन्नु तेषां देहे हे मम हे मङ्किन्नु साम्प्रोतं कथान्ते किन्नु साद्वृत्त्याः दुर्वृत्त्याः इन्नु मे सूतः राजोवाच ऐरास्तो भवां लल्लु वैभिः पुत्रोदाराधिभिः नैह येषु किं भवतः नेहमनुवध्नापि मानासं वैश्य उवाच एव मे तद्यथा प्राह भवानाशिमत् गातं वाचः इं करोमि न वध्नाति मम निष्ठुरतां मनः यहि अन्तज्य प्रीतिस्नेहं धनौलुब्धैर्नीराकृतः पति स्वजनाहार्दञ्च हार्दि येष्वेव मे मनः किमीदन्याभि जानामि जानन्योऽपि महामते यत्तेव प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःशाता दैष्मानस्यञ्च जायते करोमि किं यन्य मनस्तेष्वा प्रीतिषु निष्ठुरं मार्कण्ड्यो उवाच ततोऽस्थौ सहितौ विप्रोतं मुनिं समुपस्थितौ समाधिर्नाम वैद्य अस्तो सा च पार्थिव सत्यामः पीत्वा कूतौ यथा न्यायं यथार्थाहं तेनाक्षङ्गवीरम् उपविष्टौ कथाः काश्चिश्चक्रोतु वैश्य पार्थिवौ राजयुवाच भगोवं यावाहं द्रष्टुमिच्छामेकं वदस्य तत् दुःखाय यन्मे मानसः सश्चित्तायात्तोतं वीणा ममोत्वङ्गममो राज्यस्य राज्याङ्गेश अखिलेष्वपि जानतो योऽपि यथा गस्य इमे तन्मुनिसत्यम् आयञ्च निःस्रीतः पुत्रैर्दारैर्धृत्यैस्तथो जजीतः सजनेना च सन्त्यक्यस्येषु हार्दि तथाप्यति एवमेष तथाहञ्च यावत्यन्त्य दुःखीत्यौ दिष्टो दोषेऽपि विषये ममत्ताकृष्टमानसौ तात्येष
ज्ञानमोह ज्ञानीनरपि मामास्यच भवद्योस्य विवेकान्धस्य मूलता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयो गोचरे विषयश्च महाभाग जातिश्चैवं पृथक् पृथक् दिबान्धाः प्राणिनः केचिद्दात्या बन्ध्यास्तथा परे केचिद्दिव्या तथा रात्रौ प्राणी न सूर्य दृष्टयाः ज्ञानीनो मनुजाः सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानीनः सर्वे पशुपक्षी मृगादयः ज्ञानञ्च तन्मनुष्याणां यत्येषां मृगो पक्षीणां मनुष्याणाञ्च यत्येषां उर्यमन्यत् तथो भयः ज्ञानयोऽपि सति पश्ययितान पतङ्गाञ्च वाचञ्चूषु गणो मक्षाद्धीतं महात् विद्यमाननोऽपि सुधा मनुषा मनुजव्यघ्रो आभिलाष्याः भूतान् प्रति लोभात्पत्युपकाराय न भाम्येते हीन पश्यसि तथापि मम त्यावर्ते महागर्ते निपातितः महामायापभावेन संसारस्थितिकारिणः तन्नात्र विषयः कार्यो योगो निद्रा जगत्पतेः महामाया हरेष्टैष्यत्यया सङ्गमुच्यते जगत् ज्ञानीनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य महाय महामाया योयच्छति।